कुरो प्रियसखे वृत्तिं सप निजने भरतो वे प्रकृतापि रोषणतया मा स्म प्रति पं गमः भूयिष्ठम् भवदक्षिणा परिजने भगीश्वनो सेकिने यन्ते गृहिणीपदं युवतयो वा माकुल स्याधयः पातो न प्रथमं व्यवस्यति जलं युसमा स्वपि नादते या नाद प्रियमण्डनापि भवता स्नेहेन या कुसुमप्रसूतसमये यस्या भवत्युत्सवः सेयं या तिशकुन्तलापतिर्गृहम् सर्वैरनो ज्ञायता या द्यशकुन्तलेतिहृदयम् संस्पृष्टमो कण्ठया कण्ठस्तम् भीतबाष्पवृत्तिकलुषिन्ताजडं दर्शनं वैक्लव्यम् ममतावदीदृशमिदं स्नेहादरन् न्यौकसः पीड्यन्ते गृहिणीः कथम् नूतनया विश्लेषदो खैर्नवै असमान्सा ो विचिन्त्यसंयमधुना नुच्चैकुलं चात्मनः त्वयस्या कथमाप्यबान्धव कृता स्नेहप्रवृतिं च सामान्य प्रतिपत्ति पूर्वकमियम् दृश्यतया तदृश्यतया भाग्याय तमतः परं न खलु वाचं वदो बन्धुभिः यन्त्येवम् पदम् युवतयो वामाकुल स्याधयः